श्री साईबाबा अष्टोत्तरशतनामावलि ॐ सायिनाथाय नमः ॐ लक्ष्मीनारायणाय नमः ॐ श्रीरामकृष्णमारुत्यादिरूपाय नमः ॐ शेषसायिने नमः ॐ गोदावरीतटसिरिडीवासिने नमः ॐ भक्तहृदयालयाय नमः ॐ सर्वहृद्वासिने नमः ॐ भूतावासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ सर्वाधाराय नमः ॐ भक्तावनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यदाय नमः ॐ बुद्धिसिद्धिदाय नमः ॐ पुत्रमित्रकल्त्रबन्धुदाय नमः ॐ योगक्षेममहवाय नमः ॐ आपद्बान्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिसर्वापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यानाय नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगतः पित्रे नमः ॐ भक्तानां मातृधातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपरादीनाय नमः ॐ भक्तानुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमप्रदाय नमः ॐ संशयहृदय दौर्बल्यपापकर्मवासनाक्षयकराय नमः ॐ हृदयग्रन्थिभेदकाय नमः ॐ कर्मध्वंसिने नमः ॐ शुद्धस्तत्त्वस्थिताय नमः ॐ गुणातीतगुणात्मने नमः ॐ अनन्तकल्याणगुणाय नमः ॐ अमितपराक्रमाय नमः ॐ जयिने नमः ॐ दुर्धर्षाक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अविघातगतये नमः ॐ रहिताय नमः सर्वशक्तिमूर्तये नमः ॐ सुरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूपाव्यक्ताय नमः ॐ अचिन्त्याय नमः ॐ सूक्ष्माय नमः ॐ सर्वान्तर्यामिणे नमः ॐ मनोवागतीताय नमः ॐ प्रेममूर्तये नमः ॐ सुलभदुर्लभाय नमः ॐ असहायसहायाय नमः ॐ अनाधनादधीनबन्धवे नमः ॐ सर्वाभारभृते नमः ॐ अकर्मानेककर्मसु कर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ सताङ्गतये नमः ॐ सत्परायणाय नमः ॐ लोकनाथाय नमः ॐ पावनानघाय नमः ॐ अमृतांसवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतपश्चर्यादिसुवृताय नमः ॐ सत्यधर्मपरायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः ॐ कामाधीषढ्वैरीध्वंसिने नमः ॐ अभेदानन्दानुभवप्रदाय नमः ॐ समसर्वमतसम्मताय नमः ॐ श्रीदक्षिणामूर्तये नमः ॐ श्रीवेङ्कटेशरमणाय नमः ॐ अद्भुतानन्दचर्याय नमः ॐ प्रसन्नार्तिहराय नमः ॐ संसार सर्वदुःखक्षयकराय नमः ॐ सर्ववित् सर्वतोमुखाय नमः ॐ सर्वान्तर्बहिः स्थिताय नमः ॐ सर्वमङ्गलकराय नमः ॐ सर्वाभीष्टप्रदाय सर्वा नमः ॐ समरसससन्मार्गस्थापनाय नमः ॐ श्री समस्तसद्गुरुसायिनाथाय नमः इति श्री साईबाबा अष्टोत्तरसतनामावळीसमाप्तः